इतरत्र वृत्ति सारूप्यं प्राप्तस्य प्रमातुः योगिनः विक्षिप्तावस्थायां यद्वा व्युत्थानदशायां तत्र भवति बहिर्मुखतया प्रसरः ससृक्षोन्मेषः। तो योगिनः किं योगी वयः स्वेच्छया योगी वयः यस्यैव स्फुरणं सदात्मकम् असत्कल्पार्थकं भासते ज्ञानं यस्य चक्षुना यह योगी वयः स्वेच्छया स्वयं स्वात्मानं यथा योगिनः प्रकृत्या पुरात् कायव्यूहारिकं निर्माय विहरन्ति एवमेव शिवः अपि सृष्टिं निर्माय तस्मिन् षट्त्रिंशत् तत्त्वात्मकं रूपं विभर तत्र माया शून्य प्रमाता माता माया प्रमातादिरूपेण शिवः तत्र विहरति। तो शून्य प्रमातृत्व पर्यन्तम अर्थात माया पर्यन्तम सर्वं प्रपंचम यत्र भस्मसात् भवति तस्य स्थानस्य नाम भवति करवीर। करवीर नाम श्मशानम्। स्वच्छन्दतन्त्रे अष्टौ श्मशानानि सन्ति। श्मशानम् अष्टौ अष्टविधा श्मशानानि सन्ति। तेषु एकः करवीरः अपि वर्तते। मुख्यत्वात् तत्र करवीरः तम श्मशानमसि हृदगतम त्वं वीराणां हृदयस्थितं श्मशानं यत्र परमशिवः प्रमथगणेन सह अर्थात विहरति क्रीडति। आक्रीडः श्मशानेषु आसमन्तात् क्रीडति। सर्वाधिकं शिवः सर्वव्यापकः सन्नपि ईदृशे श्मशाने सर्वाधिकं क्रीडति सर्वाधिकं प्रसन्नः भवति। तो तत्र नित्यभात रुचिः विश्वघस्मरं यदा एकस्मिन् श्मशाने यत्र गुणबाधयः वह्नौः निक्षिप्यन्ते तत्र भस्मसात् भवन्ति एवं विश्वघस्मरं सम्पूर्णं विश्वप्रपञ्चं भगवत्याः विश्वघस्मरम् इति श्मशानस्य विशेषणं वर्तते। तो हे उमे त्वं वीरहृदगतं सविकल्प समाधि काले साधक हृदगतं श्मशानमस्ति। श्मशान पदार्थः पूर्वमुक्तः। श्मशान पदार्थः तत्र एका व्युत्पत्तिः अपि श्मशानस्य क्वचित् मया अधीतं। श्मशान इति श्मा नाम भवति श्मशान रूपलयः। श्मशः माने शवः तत्र यत्र शवादीनां भवति यत् यस्मिन् देहादिवासना देहाभिमानादिकं यत्र परित्यज्यते आसमन्तात् तस्य स्थानस्य नाम एवं विधाव्युत्पत्तिः श्मशानपदस्य वर्तते। तच्च श्मशानं चिदिशक्तिरूपतया श्रीविद्या क्रमे श्मशानम् अभिवन्द्यते। पितृवनम् अभिमन्येत तर्हि एव पितृवनं तत्र देव्याः रूपं भवति अतएव पितृवनम् अभिवन्द्यते। त्वं श्मशानमसि वीरहृद्गतं विश्वघस्मर विश्वलयाधिष्ठानत्वात् दुर्निरीक्षमपि सगलप्रमाणगोचरीभूतमपि न शून्यमपि। यदि विश्वघस्मरं विश्वम् आत्मसात् कृते सति किमपि न वशिष्येत चेत् तर्हि तो बौद्धानां पार्श्ववर्तिनः भविष्यामः। अतएव विश्वघस्मरः विश्वस्य लयस्य यत्र विश्वं लयमेति तस्य नाम तस्य अधिष्ठानत्वं। साधिष्ठानभ्रमः भवति अस्मदादीनां निरधिष्ठानभ्रमः भवति बौद्धादीनां। तो तत्र विश्वे आत्मसात् कृते सति अपि तत्र अधिष्ठानभूतं चैतन्यं तत्र निवसति और विश्वघस्मर शेषित्वं तर्हि एव प्रोक्तं सदोदितं। नित्यभात रुचिः दुर्निरीक्षमपि सन्निकेतनं। दुर्निरीक्षं तत्र वासनावद्भिः यद्वा शास्त्रादिभिः अनुपकृतैः केवलं चाक्षुषं प्रत्यक्षादिभिः यद् ये दिदृक्षन्ति तेषां कृते दुर्निरीक्षम्। आगमावलोकनेभ्यः
श्मशानादीनि श्मशानादीनां यादृशी परिभाषा वर्तते तम् आगममुखेन अधिगम्य तदनन्तरं भवति तस्य दर्शनम्। अत एव दुर्निरीक्षम्। शून्यमपि न शून्यमपि विश्वगस्मरं विश्वम् आत्मसात् कृते किमपि अवशिष्यते तन्न अधिष्ठानम् अवशिष्यते प्रपञ्चारोपिताकारस्य तत्र एकान्ततः बाधः भवति। सर्वं मिथ्यात्वनिश्चयदार्ढ्यम् इदमः श्मशानं भवति। महाश्मशानं काशी एव भवति। काश्याः पर्यायः महाश्मशानम् इति वर्तते न वा? एवम् आचार्य, महाश्मशाने महाश्मशानं काशी एव तावत् काशिकायाः पर्यायः महाश्मशानम्। तत्र नित्यभातरुचिः भादीप्तौ दीप्तौ काश शब्दः काश इति दीप्त्यर्थम् अपि भवति। काशी काशते भाति इति। तो नित्यभातरुचि विश्वगस्मनं यत्र यस्यां प्रपञ्चे मिथ्यात्वनिश्चयदार्ढ्यं मञ्जसैव जायते। संसारस्य क्षयिष्णुत्वं कृतकत्वं नश्वरत्वं तत्र स्थित्वा एव स्वयमेव ज्ञायते। और तन् दुर्निरीक्षमपि सन्निकेतं सद्भूतस्य वस्तुनः निकेतनं तादृशं श्मशानं महाश्मशानं तवैव रूपम्। वीरहृदगतं क्षीण तत्र वीरहृदगतं वीराणां योगिनां वा तत्र विकल्पादिक्षयः भ्रूमध्ये हृदगतं क्वचित् भ्रूमध्येपि हृदगतं भवति। वीराणां यद्वा ये न्यासादिषु निरताः तेषां सर्वं मुखमण्डलम् एव काश्याः मुखे न्यासः क्रियते। तादृश्यां काश्यां क्षीणवृत्तिः करवीरमृज्यसे। तत्र भवति करवीर नाम श्मशानं। तो तत्र किं भवति जात्यैकवचने एक श्मशाने उल्लिखिते सति सर्वेषामेव अष्टानां ग्रहणं भवति। तत्र करवीरः केदारः और किं भवति उज्जयिनी और कुछ कांची अपि श्मशानम् इति। करवीर कांची उज्जयिनी इत्यादि अष्टौ स्वच्छन्दतन्त्रे आसीत्। अन्यत्र एवं न प्रसिद्धं, किन्तु स्वच्छन्दतन्त्रे स्वच्छन्दभैरवस्य मण्डलनिर्माणे अष्टश्मशानानां तत्र उल्लेखः अर्चनं च क्रियते। तेषु मुख्यत्वात् करवीर एव अत्र उल्लिखितम्। इयमेव तदा तव पूजा अन्य अत्र निर्विकल्पसमाधौ सर्ववृत्तीनां संशयात् क्षीणवृत्तिकरवीरश्मशानं त्वम् इज्यसे साधकैः तत्र भवत्याः पूजनं भवति। तत्र वृत्तिविसर्जनम् एव भगवत्याः पूजनं। यत्र वृत्ति प्रवाहरूपकं पूजनं। लं पृथिव्यात्मकं गन्धम् अहम् आकाशात्मकं पुष्पं यं वायुव्यात्मकं धूमम्। और एषां काश्मीरकाणां क्रमे तु आदौ पुष्पं भवति गन्धात्मकः। तो तत्तत् संप्रदायानुरोधेन यस्य उपचारेषु यादृशी बुद्धिः क्रियते तां बुद्धिं निधाय यद उपचारः भवति तत्तु भवति वृत्तीनाम् एकाग्रतया तत्समर्पणम्। किं तदम् उपरितम् अश्नामि किं श्लोकः वर्तते गीतासु। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति प्रयतात्मनः उपहृतम् अश्नामि। अर्थात निरुद्ध तत्र विक्षिप्तस्य अत्र प्रसंगः नास्ति। मूढेन समर्पितम् अपि ईश्वरं न प्राप्नोति। क्षिप्त विक्षिप्त मूढ भूमिकासु ईश्वरेण न स्वीक्रियते। अर्थात ईश्वरं न प्राप्नोति। प्रयतात्मनः अर्थात एकाग्रचित्तवृत्तिना यद्दीयते तद्भवति मदर्पणम् ईश्वरार्पणम्। अनभिधेन यद्दीयते तदीश्वरार्पणं न भवति। ये रागानुगा भक्ति इत्यत्र और आतुर केषाञ्चित् एव अपवादः। उत्क्षिप्य साम्बुजकरं गिरमा कृच्छ्रात् तत्र करिराजस्य हस्तिनः तत्र अति आर्तस्य आर्तदशायां यत् भगवतः नारायण अखिल गुरु भगवन् नमस्ते इति ब्रुवतः
यत् आसीत् तत्रापि अवधानं वर्तते। पूर्वं प्रोक्तं दृष्ट्वा गुरुत्मति हरिं खौपात्त चक्रम्। यदि इतस्ततः मनः मनस्यन्नं वचस्यन्नं दृष्टिरन्यन अन्यत्र पातितः एवं विधेन अनवहितेन यदि ईश्वराय समर्प्यते तत् ईश्वरेण न स्वीक्रियते, तद् नैव प्राप्नोति, ईश्वरं न प्राप्नोति। प्रयतात्मनः अश्नामि, प्रयतात्मनः यद् प्रयत्नं तत् स्वीकरोमि, एवं भवति बाह्यार्जनम्। किन्तु निर्विकल्प समाधि काले सर्ववृत्तीनां संशयात्, तो निरुद्ध एकाग्र चित्त वृत्ताकेन यद्दत्तं तत् ईश्वरं प्राप्नोति। निरुद्ध चित्त वृत्ताकः तत्र वृत्तीनाम अभावात् किमपि तत्र पूज्य पूजक भावः नन्द्रनम्य भावः नावशिष्यते। तो तत्र भगवत्याः अर्थात परमेश्वरस्य साक्षात् सप्रकाशात्मनः परमेश्वरस्य विमर्श शक्तिः निर्विकल्प समाधि दशायाम् एव समर्च्यते। क्वचित् वृत्तीनां प्रवाह अंतर्मुखतया सर्वासामेव वृत्तीनाम् अंतर्मुखतया तत्र मूल किं भवति चिति चिति शक्त्यां प्रविलापिते सति चितिशक्तिः स्वयं च ईश्वराश्रिता ईश्वरेण विना भावभूता एवं एकाग्रचित्तवृत्ताकेन बहिर्मुखतया यत् यत् प्रदत्तं तद् निर्विकल्प समाधौ न सिद्ध्यते। तो निर्विकल्प समाधौ इज्यसे क्षीणवृत्ति करवीरम इज्यसे। वृत्ति क्षये सति वृत्तीनां विकल्पानां यदानीं सर्वदा क्षयः भवति, इदानीम् एकाग्र चित्तवृत्ताकाः एकाग्रतया यत् समर्प्यते तत् ईश्वरं प्राप्नोति। किन्तु यत्र वृत्तयः एव क्षीणाः अत्र क्षयः नाम निरोधाः। यथा चित्तवृत्तीनां मनसः संकल्प विकल्पात्मकत्वात् संकल्प विकल्पयोः क्षये सति मनः नाम नावशिष्यते किमपि। एवमेव तत्र बुद्धेः अवसायात्मकत्वात् अवसायाः निश्चयस्य प्रक्षये सति तत्र किमपि बुद्धिनाम नावशिष्यते। एवमेव चित्तस्य पंचवृत्त्यात्मकत्वात् पंचवृत्त्यात्मकत्वे सति वृत्तीनां संक्षये सति वृत्तिप्रहाणे वृत्तिविसर्जनं सम्यग् समाधिरभिधीयते इति कस्यचित् योगशास्त्रे। वृत्तिविसर्जनम् अत्र अस्य अर्थः वस्तुतस्तु ब्रह्माकारवृत्तिः चरम मनोवृत्तिर्विसर्जनं समाधिर्भवति इति तत्र अभिप्रेतं, किन्तु इहापि सुसंगतम्। अत्र पंचविधानां वृत्तीनां पंचतया वृत्तयः यदानीं विसृज्यन्ते तदानीं तेषां निरोधः यद्वा हयः मन्यते। सर्ववृत्तीनां संशयात् क्षीणवृत्तिकरवीरं श्मशानं त्वम् अभिज्यसे। तो वृत्तीनां परतरे यः एकान्ततः विरक्तेभ्यः येषां इंद्रिय विषयेन्द्रिय सन्निकर्ष जन्य प्रतीतौ एकान्ततः मिथ्यात्व बुद्धि सुदृढ़ा जाता तेषां भवति तत्र निवासः। तो तत्र तेभ्यः करवीर नामके श्मशाने हे भगवती तव अर्चनं क्रियते, तव पूजनं क्रियते। तव पूजनम् अत्र कथं स्यात्? तो तत् क्व प्राप्स्यामः एवं विधं श्मशानं वीराणां हृदगतम्। तो अस्य ईर्यसे इति पाठः भवति। ईर्यसे उच्यसे तदर्थः। श्मशानमसि इत्यनेन करवीरम् ईर्यस इत्यस्य साम्यं भवति। अर्थात् सम्पूर्णं श्मशानक्षेत्रम् एव भगवत्याः स्वरूपं वर्तते। अथ साम्प्रतं प्राग अनुक्त आगमार्थोपन्यास मुखेन मातु स्तुतिश्चिकीर्षिता चिकीर्षिता सा च अयम् आगमार्थः क्षेत्रपाल आत्मा। तो श्मशाने तत्र श्मशानस्य अधिष्ठाता कश्चित् क्षेत्रपालः भवति, अधिदेवता भवति। एवमेव वीराणां हृदगते यत् करवीर श्मशानं भवति तस्य क्षेत्रपालः आत्मा।
तत्र क्षेत्र क्षेत्रज्ञ विभाग नाम त्रयोदशमे अध्याये भगवता त्रयोदशे अध्याये अस्य बहु विस्तीर्णं वर्णनं प्रोक्तं, किन्तु महानय प्रकाशेऽपि चतुर्थ उदये चतुर्थ श्लोके क्षेत्रं तस्य पालकोऽधिष्ठाता आत्मा इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्विदः इति एकवचन निर्देशेन तत्र इदं शरीरम् इति युक्ते सति भगवतः यत् शरीरं दृश्यं शरीरं सिद्धस्य षट्त्रिंशत् तत्त्वात्मकं शरीरं दृश्यं भवति। यथा लौकिकानां शास्त्रसञ्जलसम्पर्करहितानां ये चरकचक्षुः गौरः खरवः प्रांशुः कृशः पीवरः इत्यादि शरीरम् उद्दिश्य एव तेषां किं भवति क्षेत्रं नाम शरीरं। किन्तु अत्र इदम् इति पदेन यतो हि भगवान् सर्वज्ञः तो इदम् इत्यनेन अग्रे तत्क्षेत्रं यच्च यादृक्ष्ये यद्विकारी यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु इति वचनात् क्षेत्रं भवति। इदं नाम शरीरं केवलं शरीरं स्थूलं शरीरम् एव क्षेत्रं न भवति, किन्तु मनबुद्धि अहङ्कार तत्र किं किं वर्तते क्षेत्रे निर्गतः किम् एक कहा आसीत् शिवमणि त्रिपाठी जी सत्सजयो यत् प्रभावश्च तत्समासेन मे शृणु महाभूतानि अहङ्कार किं वर्तते केनचित् स्मर्यते तत्क्षेत्रं यच्च यादृक्ष्य यद्विकारी यतश्च यत् स च यो यत् प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्महुधा गीतं छन्दोभिर्विधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितः। तत्र क्षेत्रम् अत्र भवति शरीरं क्षेत्रम् अथवा क्षेत्रं शरीरं दृश्यं क्षेत्रं दृश्यं यदा ये कृषिवलादयः स्वक्षेत्रं चक्षुषा अवलोकयन्ति एवमेव शरीरं तत्र मनबुद्धि अहङ्कार अन्तःकरणं बहिष्करणं सर्वं कारणकरणप्रपञ्चं शरीरम् इति पदेन निर्दिश्यते। तस्य च पश्यन्ति मध्यमा वैखरी रूपा तिस्रो भूमिका परां वाचमादाय चतस्रः। ये अत्र व्याख्यात्रिणा तत्र स्वमनसा एव ऊहितं, किन्तु शास्त्रसम्मतम् आगम शास्त्रसम्मतोऽर्थः तत्र महानय प्रकाशसम्मतो सम्मतम् एतत् सर्वं स च क्षेत्रपालरूप तु आत्मा तुरीयवाक् रूपः। अत्र पश्यन्ति भवति वैखरी विश्वविग्रह मध्यमा भवति हिरण्यगर्भस्थानीया मध्यमा ईश्वरस्थानीया पश्यन्ति सैव वैयाकरण साधूनां पश्यन्ति दशामता इति केवलं विमर्श प्रपंचम केवलं विमर्शांशम् आदाय शाब्दी सृष्टिम् आदाय पश्यन्त्यादि भवन्ति। एवं विधा येषां विश्वतैजस प्राज्ञ इत्यादिभ्यः समन्वये कृते सति वैखरी भवति विराट रूपा विश्वविग्रह मध्यमा भवति हिरण्यगर्भरूपा सूक्ष्म शरीरं पश्यन्ति भवति कारणशरीरम् ईश्वरात्मिका परावाक् भवति तुरीयः। तो तुरीयवाक् परावाक् यतो हि तत्र अहमर्थः अपि भवति। तुरीयवाक् परमेश्वरस्य तुरीया तत्र परावाची सम्पूर्णं सृष्टि प्रपञ्चं शाब्दी सृष्टि आर्धी च सृष्टिः मयूर वटधान्यकणिकावत् तस्मिन् निगृहीतं वर्तते। तो संपूर्णं शाब्दी सृष्टिः अकार आदि मान्त्ये अंतर्भाव्यते। अकारम् आरभ्य मकार पर्यन्तं वर्णाक्षराणाम् अहमर्थे पर्यवसानम्। एवमेव शिवादि पृथिव्यन्तानां तत्त्वानाम् अपि तस्मिन्नेव पर्यवसानं भवति। एवं भवति सम्पूर्णम् एकदृष्टा तदानीमेव सम्पूर्णं करदलगाम् आमलकवत् तर्ह्येव दर्शनं भवति। यदि सम्पूर्णं दृश्यप्रपञ्चम् एकस्मिन् क्षेत्रे इति नामधेयम् एकस्मिन्नेव स्थाने समारोप्यते। आत्मा तुरीयवाग् रूप तुरीयवाग् परावाग् रूपा सा च परावाग् अनाहत नाद नदनात्
पश्यन्ति रूपः। अत्र तुरीयवाक् परायाः पृथक् उल्लेखः नास्ति। पश्यन्ति मध्यमा वैखरी रूपा त्रिस्रो भूमिका क्षेत्ररूपिणी। चतुर्थी भूमिका भवति क्षेत्रज्ञ भूमिका भवति परावाक् यद्वा तुरीयवाक् पश्यन्ति वाक्। यद् पश्यन्त्यां विकल्प कल्प कल विकल्प कल्लोलितत्वात् कल्लोलितत्वात् मानसव्यापारेण जगत्कलयन् चालयतीति जगत्चालको मध्यमा रूपः। तो मध्यमायां भवति अज्ञानस्य विमर्शे मध्यमायाम् अज्ञानस्य संयोगेन विमर्शे आश्यानता समायाति। तेन आश्यानतां प्राप्तः विमर्श एव अज्ञान संयोगेन आश्यानतां प्राप्तः विमर्श एव भवति विकल्पः। तेभ्यः विकल्पेभ्यः अविद्याया संयोगः पश्यन्त्याम् अपि स्वीक्रियते, किन्तु तस्मात् विमर्शस्य विकल्परूपेण यत् प्रसरः तत् मध्यमा दशायामेव स्फुटं भवति। विकल्प कल्लोलितत्वात् मानस व्यापारेण तत्र मनसा संकल्प विकल्पात्मकं तत्र बाहुल्यं भवति। जगत्कलयन् मध्यमा रूपः। चतुष्षष्टि संख्यानां वर्णानां विकराक्षराणां प्रयुक्ता वैखरी इति। अत्र चतुष्षष्टि इति ये तत्र संयुक्ताक्षरान् आहत्य चतुष्षष्टि संख्या भवति। यासां मित्रावरणो सदनात् दुश्चरन्ति त्रिषष्टि, क्वचित् चतुष्षष्टि संयुक्ताक्षरान् और षण्डान् सर्वान् आहत्य चतुष्षष्टि संख्यानां वर्णानां वैखरत्वात् विखरत्वात् विप्रकर्षेण खे आकाशे प्रसरन्ति इति वैखरी इति नियमात् इति व्युत्पत्त्या वैखरी विश्वविग्रह। सचात्मा सर्वतो सर्गोन्मुखः पश्यन्त्यादिक्रमेण वैखरी रूपतां प्रतिपद्यते। तन्मुखश्च वैखर्यादिक्रमेण सर्ववेद्य वर्गग्लपनः स्थानपरावाग्रूपताम् आपद्यते। तो तत्र वैखर्यादिक्रमेण अर्थात ये व्युतक्रमेण एवं स्यात्। वैखरी मध्यमायां, मध्यमा पश्यन्त्यां, पश्यन्ति पराया। तो सर्ववेद्य वर्ग ग्लपनम तत्र वेद्यस्य ग्लपनम तत्र ग्लपनम नाम भवति वेद्यं तनुतां प्राप्नोति पश्चात् नैवावशिष्यति। विशुद्ध अहमर्थात्मिका परावाक्येव तत्र अवशिष्यते आपद्यते। संहार रूप समाधि कस्मिंश्चित् योगोपनिषदि एवं लिखितं। परायाम् अंकुरी भूत्वा पश्यन्त्यां द्विदलीकृता मध्यमायां विकसिता मध्यमायां द्विदलिता वैखर्यां विकसीकृता। विलोमेन अस्तगा भवेत्, विलोमेन अस्तगा भवेत्। एवं ये वाचां तस्य अस्य फलम् अपि उक्तं। शब्दैरुच्चावचेरणी चेर्भाषितोऽपि न लिप्यते। स च सर्ववेद्य संहार रूप समाधि काले अंतस्थितः बहिस्थितश्च संकेत स्थाने निर्विकल्प समाधौ निर्विकल्प समाधि काले स्वीय परकीय प्रत्यूह परिरक्षापरः। अतः परावाचि संयमेन स एव परावाक् परमात्मा यतो हि एकः सर्वक्षेत्रज्ञं चाप्यमां विद्धि सर्वक्षेत्रेषु भारत। यदि एकैव क्षेत्रः प्रतिप्राणी प्रति अन्तःकरणावच्छिन्न अनवच्छिन्न वेदेन एकैव क्षेत्रे क्षेत्रज्ञेषु नानात्वं स्यात् चेत् तर्हि अतएवं न भवितव्यं परकीय प्रत्यूह परिरक्षा न स्यात्, स्वीय प्रत्यूह रक्षा वरं स्यात्। प्रत्यूह विघ्नानां ते प्रत्यूहानां रक्षा स्वकीया एव स्यात्। यदि परकीय रक्षा तर्हि एव भवति यदि क्षेत्रज्ञः एक एव स्यात्, स एव क्षेत्रज्ञः। तर्हि एव भगवता प्रोक्तं क्षेत्रज्ञं चाप्यमां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रादिपो बलवत्तरो अंतर्बहिश्च पीठवर्ती पूज्यः स च क्षेत्रपालः आद्यशक्ति विमर्श रूपः। ज्ञानेच्छा क्रियारूप शक्तित्रय संपन्नः
संपन्नत्वात् स एव क्षेत्रपालः आद्यशक्तिविमर्शरूपः। अत्र उभयोः एकस्मिन् क्षेत्रपालः भवति। किंच आद्यशक्तिविमर्शलब्धसत्ताक इति आद्यशक्तिविमर्श आद्यशक्तिविमर्श इत्युच्यते। आद्यशक्तिविमर्शः आद्यशक्तिविमर्शेन तस्य सत्ता लब्धसत्ताकः। यतो हि विमर्शशक्त्याः स क्षेत्रपालः अहं क्षेत्रज्ञः इति अभिमानवान् भवति, अभिमानी भवति। तेन तस्य सत्ता अर्थात प्रपंचम उद्दिश्य क्षेत्रम उद्दिश्य क्षेत्रज्ञस्य क्षेत्रज्ञः प्रपंच क्षेत्रात् स्वात्मानं विविच्य आत्मनः क्षेत्रज्ञत्वं जानाति। तद्भवति विमर्शशक्तिशबलितः सन्नैव। तो अतएव विमर्शशक्तिशबलितः क्षेत्रः आद्यशक्तिविमर्श इति उच्यते। उभयोः हेतुहेतुमतोरभेदात् अभेदात् क्षेत्रज्ञ और तद्विमर्शशक्ति इत्यनयोर्भेदाभावात् हेतुहेतुमता क्षेत्रज्ञ एव शक्तिपुत्रः भवति क्षेत्रपालः। किंच आद्यैव शक्तिरनुपाधि इति अनाख्येय इति अतः क्षेत्रपाल आत्मापि अनुपाधि अनाख्य इति उच्यते। तत्र निरुपाशक्तिः अनुपाधिः इत्यनाख्या इति उच्यते। तो पंचसु क्रमेषु सृष्टि स्थिति लय तिरोधान सृष्टि स्थिति लय तिरोधान अनाख्य और भाषा शक्ति ही तृतीयभ्यः सृष्टि स्थिति लय इति क्रमम् उल्लङ्घ्यते वर्तते। अतएव शक्ति ही अनाख्य और भाषा इति पदेनापि उच्यते। तो अनाख्य अनुपाधिरेव अनाख्यः अनाख्य और अनाख्यक्रमः भवति चतुर्थः। तत्र तिरोधान क्रिया तिरोधान शक्तेरेव प्राधान्यं भवति। भाषाक्रमे अनुग्रह शक्तेः प्राधान्यं भवति। एवं मुदे पंचम षष्ठी श्लोक व्याख्यावसरः उक्तं तत्र एव अवधेयं पुरा प्रोक्तं व्योम शब्देन च आगमेषु चिदगगनम् उच्यते। स्थूलाकाशः पंचभूताकाशः सूक्ष्माकाशः पंचीकृत पंचभूतस्य अपंचीकृत पंचभूत सूक्ष्माकाशः अर्थात तत्र पृथ्वी यः आकाशः पंचसु एव परिमितः। स्वतन्त्रः आकाशस्य मुख्य गुणः स्थूलाकाशः। यः आकाशः पृथिवी तेज वायु इत्यादिषु अवच्छिन्नः सन् गुणत्वेन अवच्छिन्नः तव सूक्ष्माकाशः। तदनन्तरं भवति चित्ताकाशः। तस्मादपि सूक्ष्मतरं भवति चिदाकाशः। ततोपि सूक्ष्मतरः परमाकाशः। तो ये परमाकाशः यत् अस्य चिदगगनं यद्वा खेचरी इति अस्य व्याख्यानावसरे अस्मिन् श्लोके परमाकाशस्य आकाशात्मिका चिदात्मिका चिदगगनरूपिणी चिदगगनरूपः व्योम इति व्योम शब्देन च आगमेषु चिदगगनम् उच्यते। अस्य क्वचित् आगमिको अर्थः तत्रापि वर्तते। योऽयं चकास्ति गगनार्णवरत्नमिन्दु गगनम् इत्यस्य बिन्दुः इति अनुस्वारः अपि क्वचित् व्योमपदेन तत्र निर्दिश्यते। तो गगनं नाम योऽयं चकास्ति गगनार्णवरत्नमिन्दु रत्नमिन्दु अत्र इन्दु एव तावद् भवति चर्मभागः गगनरूप इन्दुचन्द्रमा एव। योऽयं चकास्ति गगनार्णवरत्नमिन्दुः गगनरूप अर्णवेयः इन्दुः रत्नसदृशः इन्दुः चन्द्रमा प्रकाशते। तो गगन इति शब्दस्य चिद्गगनम् एव अत्र अभिप्रायः। तच्च न भूताकाशवत् शिवम् आधारे स्थितं किन्तु निराश्रयम्। आकाशस्य अवकाशत्वात् आकाशो अवकाशः। तत्र आकाशः अन्यत् कस्मैचित् आकाशे आकाशः क्वचित् न आहितम्।
विश्व संहार रूपे तिरोधान समाधौ वांग वा च आद्य शक्ति विमर्श रूपस्य क्षेत्रपालस्य शिवेन सह सामरस्यापत्तिर्भवति इति आगमिकः सिद्धान्तः प्रथमपद्यस्य 83तमस्य मूलभूतः। चितिशक्तिरूपायाः वामेश्वर्याः खेचरी गोचरी दीक्षरी भूचरी रूपाः चतस्रः अवस्था भेदः। ताश्चक्रमेण प्रमात्री अंतःकरण बहिष्करण भावस्वभावाशक्तयः अन्यथा डाकिनी दाकिनी काकिनी तथा शाकिनी हाकिनी चैव क्रमात् षट् षट् पंकजाधिपाः षट् चक्रेषु डकार डरलकसः इति कूटाक्षरैः विशुद्धि अनाहत मणिपुर स्वाधिष्ठान मूलाधार आज्ञा सहस्रार एषु षट् षट् षट्चक्रेषु तत्र अन्याश्च मतान्तरे विशुद्ध आगम सिद्धांते वामकेश्वर्या भगवत्या यमन्ये ये सिद्धान्तः वामकेश्वर तन्त्रातिवाहृतम् तत्र खेचरी गोचरी दिक्चरी भूचरी रूपा चतस्रः शक्तयः अवस्था भेदा भवन्ति चितिशक्त्याः षट्चक्रेषु अपि यत् भगवत्याः षट्चक्र निरूपण टीकायां मुक्ताः षट्चक्रशक्तयः खेचर्यादिकाः हाकिनी हित्वा शाकिन्यन्तः गुरुक्रमः शाकिनीमारभ्य शाकिनी पर्यन्तं तत्र शाकिनी आज्ञाचक्र और विशुद्धि चक्र सहस्रारयोरन्तराले भवति गुरूणाम् अवस्थितिः तदुक्तं महानय प्रकाशे तत्सृष्टि स्थिति संहार रूपे यो यक्रमः स्थितः तत्र तत्राक्रमत्वेन अनाख्यं प्रथमं स्मृतम् एकः क्रमः सृष्टिस्थिति संहारः एषु यः क्रमः नाम पौर्वापर्यम् आदौ सृष्टिर्भवति तस्यैव स्थितिर्भवति यदि सृष्टिरेव नास्ति तर्हि स्थितिः कस्य स्यात् यदि सृष्टिर्नाभूत् स्थितिर्नाभूत् तर्हि कस्य संहारः स्यात् केवल सृष्टि संहारयोः अनुक्रमणिका पौर्वापर्यं वर्तते तत्र अक्रमत्वेन अनाख्यं प्रथमं स्मृतम् सृष्टिक्रमे सर्वादौ अनाख्यं नाम अक्रमत्वेन क्रमम् उल्लङ्घ्य यत् वर्तते तद्भवति अनाख्य और पंचमः भाषायां तु अनाख्यस्य विगतिः न भवति एतच्च अनाख्यचक्रमपि क्वचिदुच्यते तद् यथा महानय प्रकाशे नवमः अनाख्य नाम तुरीय सृष्टि स्थिति और संहार इति एभ्यः विलक्षणः यत् तुरीयं तद्भवति अनाख्य वक्तुम् अशक्यः तत्र रात्रिलुप्ते यानुच्चार्या विशेषतः एवमेव अनाख्यः वक्तुम् अशक्यः चतुर्थम् माण्डुक्योपनिषदि अलक्षणम् अचिन्त्यमभ्युपदेशम् एकात्मसारं प्रपंचोपशमं शांतं शिवम् अद्वैतम् इत्यादिभिः तत्र किम् अचिन्त्यम् अलक्षणम् अचिन्त्यम् अव्यपदेश्यम् तत्र गिरादिभिः वाक् प्रयोगेन यस्य विधानं दुष्शक्यम् अशक्यं तद्भवति अनाख्यम् तस्य अनाख्यचक्र प्रधान प्राधान्यात् पूजनीयतया स्थितः अनाख्यचक्रम यद्यपि अक्रमम तथापि क्रमरूपम तो यद्यपि स्वतः अक्रमम अनाख्यक्रमम सृष्टिः दशायामपि भवति स्थितिदशायामपि भवति और संहारदशायां भवति किन्तु एषु असत्सु तस्य अनाख्यम् इति न भवति तदुक्तं तत्रैव अनाख्यमक्रममपि क्रमात्मैव तदाश्रयात् अनाख्यं भवति त्रिश्रीणाम् आश्रयभूतः अतएव संहाराणाम् आश्रयभूतत्वात् अनाख्यक्रमः भवति सक्रमः और स्वयं एतेषां स्वातन्त्र्येण क्रमः अपि स्यात् अक्रमः अपि स्यात् अक्रमः नाम येषु
सृष्ट्यादिषु सत्सु असत्सु अपि अनाख्यः अनाख्य और भाषा चतुर्थः पंचमः यथावत् भवति आश्रयत्वात् क्रमात्मा एव अनाख्य मन्यते तत्र क्रमः अपि न भवति भाषाक्रमे क्रमः न भवति क्रमलक्षणं तु महानः प्रकाशे तृतीये उदये भेदेश्चतुर्भिरेकस्यां शक्तौ यत् क्रमणं क्रमात् सृष्टिस्थितिलयानाख्यै सक्रमः परिकीर्तितः चतुर्भिर्भेदैः एकस्यां शक्तौ यत् क्रमणं क्रमात् तत्र सृष्टि स्थिति लय इत्यादि भेदैः एषु किं जगतः सृष्टिस्थित्यन्तकारिणी शक्ति एका भवति तत् क्रमभेदेन सृष्टि क्रमभेदेन तस्यां भेदः नैवायात् एका एव सा शक्तिः अनाख्य इति पदवाच्या अनाख्यैः चतुर्भिः तस्य नाम भवति क्रमः तर्हि एव अत्र क्रम इति पक्षे क्रमस्तोत्रेपि एवमेव सृष्टि तां सृष्टिकालीं स्थितिनाशकालीं संहारकालीं इत्यादि सृष्टि स्थिति संहार इत्यादीनां या शक्तिः येषु आसु अवस्थासु अपि या एकायाः तत्र शक्तिः यत् क्रमणं भवति तामुद्दिश्य सक्रमः सृष्टिस्थितिलयानाख्यै सक्रमः परिकीर्तितः क्रमः अत्र एक एव क्रमः चितिशक्तिरुदय त्रिधा प्रत्येकं श्री संहाराख्यं त्रिधा भिद्यमान और नवत्वं प्रतिपद्यते तत्र त्रे कृत्वा सर्वेषां नवत्वं सृष्टि स्थिति स्थिति संहार स्थिति स्थिति संहार षट् संहार सृष्टि संहार स्थिति संहार संहार एवं आहत्य नवत्वं प्रतिपद्यन्ते एतच्च एतच्चोक्तं महानय प्रकाशे तृतीय उदये श्लोकव्याख्यानावसरे इति तथैव द्रष्टव्यम् अत एवं रीत्या प्रागोक्तं गुरुक्रमं सृष्टिता अत्र गुरुक्रमम् इति अत्र गुरुक्रमः भिन्नं भवति तत्र उभयोः कदाचित् विभ्रमः मा भवति इति गुरुक्रमं सृष्टितः प्रभृति अनाख्यातम् चितिशक्तेरुदय यतो हि ज्ञानस्य क्रमः उत्तरोत्तर तत्र प्रवर्धनाय भवति अतः गुरुक्रमे सृष्टि लय अनाख्या इति भेदः प्रायशः न स्वीक्रियते आगमे प्रभृत्य अनाख्यान्तं विक्रमं च चितिशक्तिरुदयो व्याप्नोति इति आगम अभ्युपगमो मूलं च तु अशीति तमस्य द्वितीयपद्यस्य तदितत् सर्वम् उपन्यस्य मातृमाहात्म्य प्रख्यापनमुखेन स्तौति युग्मेन पठ्यतां बॉबी भट्ट जी बॉडी ये किंचित विश्वसंहरण लीलयोत्कटम् विश्वसंहरण लीलयोत्कटम् व्योमनिशश्वदुदितं निराश्रये व्योमनिशश्वत उदितं निराश्रये क्षेत्रपालमनुपाधिकोल्लसत् क्षेत्रपालमनुपाधिकोल्लसत् तद्विमर्शमभिनन्दतीश्वरे तद्विमर्शमभिनन्दतीश्वरे ये चरी प्रभृतिरम्बशाकिनी खेचरी प्रभृतिरम्बशाकिनी प्रान्त एष तव यो गुरुक्रमः प्रान्त एष तव यो गुरुक्रमः सृष्टितश्च यदनाख्यविक्रमम् सृष्टितश्च यदनाख्यविक्रमम् चक्रमे तदखिलं तवोद्गमः चक्रमे तदखिलं तवोद्गमः विश्वसंहरण लीलया उत्कटं व्योमिनी ये शाश्वत उदितं सदैव उदितं तत्तात् विश्व सृष्टि स्थिति लय तिरोधान नैरपेक्षेणैव या सतोदिता भगवती निराश्रये व्योमाकारे आश्रयः व्योमः भवति सर्वेषाम् एव भूतभौतिकानाम् आश्रयः व्योमातीतः निराश्रये महाव्योमे अनुपाधिकोल्लसत् क्षेत्रपालस्य क्षेत्रपाल तत्र पूर्वम् आगतः तत्र क्षेत्रपालमनुपालिकोल्लसत् क्षेत्रपालस्य अनुपालिकः क्षेत्रपालम् अनुपाधिकोल्लसत्
तत्र क्षेत्रपाले उपाधिराहित्यं क्षेत्रपालस्य क्षेत्रज्ञयोर्ज्ञानं क्षेत्रज्ञं क्षेत्रात् पृथक् भवति। दृग्दृश्यविवेके क्षेत्रं भवति दृश्यं, क्षेत्रज्ञः भवति दृष्टा। तो दृष्टा दृगेव न तु लभ्यते। तत्र निरुपाधिक संविदाकारत्वात् क्षेत्रपालस्य इदं इदं किम् इदमांश भूतस्य भूतात् क्षेत्रात् वैलक्षण्यं भवति। अतएव अनुपाधिक क्षेत्रपालम् अनुपाधिको लसद् त्वं त्वद्विमर्शम् अभिनन्दति ईश्वरे। ईश्वरे त्वद्विमर्शः ईश्वरस्य अभिनन्दनम् ईश्वरस्य महत् प्रमोदाय महत् आनन्दाय भवति। अत्र ईश्वर इति पदेन क्षेत्रपाल उपरि अनेन अत्र व्याख्यात्रेण क्षेत्रपाल इति भवति विमर्श एव। विमर्श अविनाभूतः क्षेत्रपालः, विमर्श शक्ति सबलितः अभेदात् विमर्श शक्ति संपृक्तः भवति क्षेत्रपालः। अतएव क्वचित् तु क्षेत्रपालः विमर्श अर्थात देवी पुत्र एव क्षेत्रपालः मन्यते तत्र साधारणेषु साधारण आगमादिषु। तो तत् क्षेत्रपाल उपाधिना उपाधिको उल्लसत् त्वद्विमर्शम् अभिनन्दति ईश्वरे। क्षेत्रगी खेचरी प्रवृत्तिरम्ब शाकिनी खेचरी गोचरी भूचरी खेचरी दिक्चरी गोचरी भूचरी इत्यादिषु शाकिनी प्रांत एष तव यो गुरुक्रमः। अत्र खेचरी मन्ये भवति डाकिन्याः उपलक्षणम्। ये डाकिनी शक्तिः भवति डाकिनी विशुद्धि चक्र नलिया रक्तवर्णा त्रिलोचना किं वर्तते वडि जी स्वामी चलना था उसमें आदि प्रहरण वदनैक समन्विता पायसान्न प्रिया त्वक्स्था पशुलोक भयंकरी जी अमृतादि महाशक्ति समृता डाकनेश्वरी सा डाकिनीश्वरी एव तत्र आकाश संबंधात् खेचरी इति पदेन अपि निर्देष्टुं शक्यते। खेचरीमारभ्य शाकिनी पर्यन्तम् डाकिनी रागिनी लागिनी डरका सा साकिनी। तो साकिनी एव शाकिनी तत्र दंत तालभ्य और दंत मूर्धन्य दंत्य भेदेन साकिनी एव शाकिनी। तदनन्तकालिनी साकिनी हाकिनी भवति भ्रूमध्ये और याकिनी भवति सहस्रारे। भ्रूमध्य साकिनी भ्रूमध्यम आरभ्य उपरि पर्यन्तं सहस्रार पर्यन्तं गुरूणां चक्रं भवति। गुरुचक्रेश्वरी इति आगमे प्रसिद्धम्। तो सृष्टितश्च यदनाख्य विक्रमम् चक्रमे तदिखलं तवोद्गमः। तव उद्गमः अर्थात् चित्शक्ति रूपिण्याः अनाश्रितायाः व्योमाकारायाः उद्गमः उद्भवः तत् भगवत्या आविर्भावः कथं भवति। यः खेचरी प्रभृति शाकिनी पर्यन्तं तव यः गुरुक्रमः यो गुरुक्रमः। तत्र गुरुक्रमः पञ्च गुरवः भवन्ति। व्योमेश्वरी व्योमगाम्बा व्योमचारिणी व्योमस्थाम्बा एतासि खेचरी गोचरी दीक्षरी भूक्षरी इत्यादीनाम् अधिष्ठात्र्यः सन्ति। पञ्चव्योमाम्बा पञ्चव्योमाम्बा आसां भैरवाः भवन्ति। आदि अनादि अनामय अनंत चिदाभास व्योमाम्बा। तो तत्र भवति गुरुक्रमः। तदनन्तरं भवति नवव्योमाम्बा। नवव्योमाम्बा उन्मनी समनी व्यापिनी शक्ति नादनादांत इत्यादि बिंदु नाद नादांत अनाहत बिंदु इंदु पर्यन्तानां नवनादानां तत्र गुरुक्रमः भवति। तदनन्तरं सिद्धौघ मानवौघः भवति। तो सृष्टितः यत् अनाख्य विक्रमम् अर्थात् चतुर्धा विक्रमः सृष्टि स्थिति लय और अनाख्यः चतुर्विधं यत् विक्रमं चक्रमे तत् चतुर्विधः यत् भगवत्याः ये क्रमः भवति। क्रमः तत्र क्रमः अत्र पादविक्षेपः क्रमः पौर्वापर्यम् आनन्तर्यम् अपि भवति। क्रमः अत्र अस्य बहुविधाः अर्थाः क्रमस्य ऊहितुं शक्यते। किन्तु यत् अनाख्य विक्रमं सृष्टिक्रमम् आरभ्य अनाख्यापर्यन्तं यद् भगवत्याः तत्र व्याप्तिः भवति
तत् एषु क्रमेषु यद् भवत्याः गमागमः भवति तद् भवति तत् अखिलं तवोद्गमः इत्येव भगवत्याः प्रादुर्भावः उद्गमः तत्र एवमेव उद्गमः। नित्यापिसा जगन्मूर्ति ये किं वर्तते चण्ड्यां पृच्छति राजा सुरथः तस्य बहुधा व्युत्पत्तिर्बहुधा श्रूयतां मम नित्यैव सा जगन्मूर्ति ये किं ये चण्ड्यां वर्तते सप्तशतीपाठे तस्यापि तत्समुत्पत्ति देवानां कार्यसिद्धत्वम् आविर्भवति या सदा उत्पन्नेति तदा लोका सा नित्याप्यभिधीयते। सा नित्या सती अपि तस्या उद्गमः भवति। उद्गमः नाम तस्य कदाचित् तत्र उद्गमः यथा हिमवतः गृहे उमा इत्यादीनां पुत्री रूपेण तदुद्गमः अत्र नाभिप्रेतम्। यत् अनाख्यविक्रमं तत्र अनाख्यादिदशासु यत् चित्शक्त्याः सङ्क्रमणं भवति गमागमः भवति तस्यैव भगवत्या उत्पत्तिः इति। उद्गमः यद्वा उपरि तस्य भगवत्याः चित् शक्त्याः चतुर्विधः तत्स्पन्दनम् एव उद्गमः। इदं पद्यद्वयम् अपि प्रतीकोपन्यासमुखेनैव व्याख्यातप्रायम् इति न पुनः प्रयत्यते। अथ इदानीं सनिकेत निर्निकेत भेदेन पदद्वयं दर्शयन् तत्र भगवत्याः सृष्टिः संहार अनाख्यारूपेण यत् क्रमणं भवति क्रमहेतुत्वं सृष्टि स्थितेन सृष्टस्य स्थिति संहार और स्वयं आत्मानं तिरोधदाति स्वयं च तस्य अनुग्रहादि विधौ यत् चतुर्विधः भगवत्याः गतिर्भवति चतुर्विधा स्वात्मानं परिणमति तदैव भवति भगवत्याः उद्गमः। अथ इदानीं सनिकेत ये चतुर्विधः चतुर्प्रकारां भगवतीं निरूप्य तदनन्तरं तादृशीं अनाख्यरूपिणीं भगवतीं स्तुत्वा इदानीं महाकविः द्विप्रकारां सनिकेत निर्निकेत भेदे। सनिकेतः किं पदाधिष्ठातृतया सनिकेत पदाधिष्ठातृतया तस्य कार्यरूपेण उपलक्षिता सनिकेता। निर्निकेता तत्र निर्निकेता यद् सर्वाधिष्ठानभूता सर्वं प्रपञ्चं यस्याम् अन्तर्भूतं तस्याः कश्चित् निकेतः अन्यः कश्चित् तस्य निवासः न सिद्ध्यति अत इव निर्निकेता। तद्वयोल्लसितमम्ब वर्तते तद्वयोल्लसितमम्ब वर्तते यत्र नित्यमिह सामरस्यतः यत्र नित्यमिह सामरस्यतः सन्निकेतपदनित्यजृम्भितो सन्निकेतपदनित्यजृम्भितो उल्लास एष तव मे पुरस्सरः। उल्लास एष तव मे पुरस्सरः। तो भगवत्या द्विप्रकारः सनिकेत रूपम् अनिकेत रूपम्। यत्तद्वयोल्लसितमम्ब वर्तते यत्र नित्यमिह साम नित्य सामरस्यतः सामरस्ये ईषत् पार्थक्यं परिकल्प्य विभाव्य तद् द्वयोल्लसितं द्वयोः शिवयोः यत् उल्लसितं रूपं वर्तते तस्यैकस्य शिवस्य मायिक गुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षय क्षमतमां मूर्तित्रयीं तां नमः। तो तद् एकस्मिन्नेव शिवे यत्र ऐश्वर्यवती ईश्वरेत्यविधेया अविधया एकान्तिक्युपेतासि ब्रह्मणि उमाश्लेषतः नित्यशुद्धे ब्रह्मणि उमा अर्थात स्वातंत्र शक्ति श्लेषतः तत्र सशक्षोन्मेषः जायते। तो तत्र द्वयोल्लासितः शिवयोः आदौ यावत् एकः सद्वितीयत्व वर्जितः सद्वितीयत्व वर्जितः एक एव अखण्डैकरसाकारतया अवस्थितिः तावद् ब्रह्म एव। यदानीम् ईषत् स्फुटितद्वैतः शिवयोः का अर्धमृगलमिव बृहदारण्यकोपनिषदि अर्धमृगलमिव भवति। ईषत् प्रस्फुटित दशायां भवति शिवयोः किंचित द्वैत उल्लास द्वैतस्य यत् उल्लासः भवति तत्र नित्य सामरस्य
सामरस्ये सति अपि तत्र सशिक्षोन्मेषेण किञ्चित् द्वैत अभ्यागमः भवति। द्वैतः सन्निकेतपद नित्यजम्भितोल्लास एष तव मे पुरःसरः। तो तत् कथं भवति? सन्निकेतः निर्निकेतः अद्वयदशायां तत्र यत् इदानीं सशुक्षोन्मेषात् पूर्व निस्तरङ्गदशायां भवति अद्वयोल्लासः। द्वयोल्लासः भवति सनिकेतदशायां। तो एष जृम्भितो उल्लास एष तव मे पुरःसरः। तव मे पुरःसरः इदानीं तो मम पुरःसरः प्रपञ्चरूपेण मम पुरोवर्ती, अर्थात् तत्र भगवत्याः यत् नित्य सामरस्यतः अद्वयोल्लासः तत् ईषद्द्वैतभावम् आश्रित्य सन्निकेत पदरूपेण नित्यजृम्भितः यदुल्लासः तत्र आगमिकानां मते यथा किं भवति भूयस्यात् प्रतिमीलनम्। ये सततम् इति पदस्य पञ्चकृत्यानामपि सातत्यं कैश्चित् स्वीक्रियते। सृष्टिस्थितिलय तिरोधानानुग्रह सर्वाणि पञ्चकृत्यानां सातत्यं भवति, सकृदेव सृष्टिः न भवति। अत एव अत्र तत् सन्निकेतपद भवत्याः यत् सन्निकेतपदं पूर्वार्धेन निर्निकेतपदं स्तौति, अवरार्धेन सन्निकेतपदं स्तौति। सन्निकेतपदमित्यजृम्भितो उल्लास एष तव मे पुरःसरः तव यत् नित्यजृम्भित उल्लासः जृम्भणं भवति भगवत्याः जृम्भणं विस्तारः सशिक्षोन्मेषेण और तत्र सृष्टिस्थितिलय तिरोधान और अनाख्य रूपेण यद् भगवत्याः प्रसरः भवति तत्तत् कृत्य सम्पादनार्थं यत् भगवत्याः तत् प्रपञ्चाकारेण अपि मम पुरतः वरीवर्ति तमहं प्रणौमि तस्यैव रूपस्य अर्थात् स्थूल विश्वरूपात्मिकां भगवतीं वैखरीदशामापन्नां भगवतीम् अहं नौमि प्रणौमि इत्यस्य निगूढोऽभिप्रायः। भोग्यभोक्तृरुचि घस्मरं मनः भोग्य भोक्तिरुचिकस्मरं मनः पञ्चवाहमयमुच्यते तव पञ्चवाहमयमुच्यते तमः निर्निकेतपदमेति यत्र ते निर्निकेतपदमेति यत्र ते कोऽप्यसौ सततमध्वरोत्सवः। कोऽप्यसौ सततमध्वरोत्सवः। अध्वरोत्सवः अध्वरः होमः अध्वरः होमः भवति यज्ञरूपोत्सवः। तो तस्मिन् सातत्यं भवति। सन्निकेतः सन्निकेतपदेपि भगवत्याः विजृम्भणं भवति, निर्निकेतपदेपि भगवत्याः विजृम्भणं भवति। प्रिये सततम् अध्वरोत्सवः। अध्वरोत्सवे यदा तत्र सर्वत्र किं भवति उपस्करेषु और तस्य वेद्यां यजमानादिषु सर्वत्र ब्रह्मबुद्धिः क्रियते। एवं सर्वं भवति एव स्वयं भोक्तृभोग्यरुचि इत्यादि रूपेण पञ्चवाहमयं स्वात्मानं परिभाव्य यज्ञादिकारेण प्रसरति, स्वयं च सर्वम् उपसंहृत्य स्वस्मिन् प्रविलापयति। तो एवं सन्निकेतपदे यद् भगवत्याः जृम्भणम् और निनिकेतपदे भगवत्याः या शिवेन अविनाभावेन या अवस्थितिः तादृशः नित्योत्सवः नित्ययज्ञात्मकः उत्सवः कश्चित् विचित्रम् अहो इति तस्य कोऽप्यसौ सततमध्वरोत्सवः यन्निर्निकेतपदं यत्र ते हे भगवती यत्र तव निर्निकेतपदं वर्तते तत्र ये अध्वरोत्सवस्य सातत्यं भवति। अर्थात् अस्मिन् सृष्टिरूप अध्वरः स्थापितः जग्नेन जज्ञमयजन्ति देवाः तानि धर्माणि प्रथमान्यासन्। प्रथमं सृष्टियज्ञं विधाय तस्य स्थितियज्ञः संहारयज्ञं, संहारे तु सम्पूर्णं सृष्टिप्रपञ्चं स्वस्मिन् प्रविलाप्यते। तदनन्तरम् अनाख्यरूपेण स्वयं तिष्ठति।
पुनः तस्य भूयः स्यात् प्रतिमीलनम् इति कृत्वा पुनः सृष्ट्यादिक प्रपञ्चस्य यद् पुनः आवृत्तिर्भवति पञ्चकृत्यानां तो एवम् अस्य अध्वरोत्सवस्य कश्चित् सातत्यं महत्वैचित्र्यं तव भगवत्याः ये अस्य सृष्टिचक्रस्य सृष्टियज्ञस्य यद्वा स्थितियज्ञस्य संहारयज्ञस्य और अनाक्षयज्ञस्य ये अध्वरे यत् सातत्यं भवति स कश्चित् विलक्षणः तत्र अतीव आश्चर्यं वर्तते नित्योत्सवः अस्य नित्योत्सव एकः तत्र तन्त्र एव वर्तते नित्योत्सवतन्त्र अस्य द्वितीयं पूर्णसत्त्व रज आदि हृदगताधिष्ठिता त्वखिललोकवाहिनी पंचदा वहसि शाश्वतोदया सिद्ध सिंधुरिव सिद्ध सेविता सिद्ध सिंधु यत पंचनद्या सस्रुतसः इत्यादिषु वैदिकेषु सिद्ध सिंधु यत् वर्तते पंच सिंधवः तद्वत् पंचवाह इति प्रथमे श्लोके यदा गच्छति तत्र प्राणानां वृत्तीनां व्यपेक्षया पंचवाहमयमुच्यते तमः तो ये पंचवाहमय तमः यत् उच्यते तत्रापि भगवत्याः तत्र पंचानां प्राणे जुहति प्राणः अपाने जुहति प्राणः प्राणं प्राणे पानं तथा परे इत्यादि गीतासु यत् प्रोक्तं तया रीत्या पंचवाहानां पंचसततं यत् अध्वरोत्सवः तत्र पंचवाहेन समन्वयः अग्रिमे श्लोके भविष्यति। ओम नमो हम अस्य पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्मा परमार्थ परमार्थावभास। चल प्रणम्य स्वामी कृष्ण।